श्रीगुरुभ्यो नमः हरिः ओ, ओ। अस्मा च समे मे मृत्तिका मृत्तिका च समे मे गिरयः गिरयश्च समे मे पर्वताः पर्वताश्च समे मे सिकताः सिकताश्च समे मे वनस्पतयः वनस्पतयश्च समे मे हिरण्यम् हिरण्यम् च समे यः अयश्च चमे मे सीशम् सीसम् च क्षमे मे त्रपो त्रपुश्च चमे मे त्रपु, श्यामम् श्यामम् च समे मे लोहम् लोहम् च चमेग्निः अग्निश्च क्षमे मा आपः आपश्च चमे मे विरुधः विरुधश्च चमे म ओषधयः ओषधयश्च चमे मे कृष्टपच्यम् कृष्टपच्यम् च कृष्टपच्यमिति कृष्टपच्यम् चमे मे कृष्टपच्यम् अकृष्टपच्यम् च अकृष्टपच्यमित्यकृष्टपच्यम् च मे ग्राम्याः ग्राम्याश्च च मे पशवः पशव आरण्याः आरण्याश्च यज्ञेन यज्ञेन कल्पन्ताम् कल्पन्ताम् वित्तम् वित्तम् च मे मे वित्तिः वित्तिश्च चमे मे भूतम् भूतम् च मे मे भूतिः भूतिश्च चमे मे वसो वसु च चमे मे वसतिः वसतिश्च चमे मे कर्म कर्म च चमे मे शक्तिः शक्तिश्च चमेऽर्थः अर्थश्च चमे म एमः चमे म इतिः इतिश्च चमे मे गतिः